शिवतमा शिवम् बभूवते धनुः शिवाशरव्यायातवदयानोर्द्वरुणया राते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तनुवाशन्तमया वीषन्दाभिजाकशी यामिषम् गिरिशन्तहस्ते विभर्षस्वरे शिवाङ्गिरित्रदाङ्गुधुमाहिगुंसे पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसे यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असत् अध्यवोचदति भक्ता प्रसमोदैव्यो द्विषक अहेकश्च सर्वान् जन्मयन् सर्वाष्टयादुधान्यः असव्यस्ताम्रो अरुण उदभभ्यस्व मङ्गलः हे जयमागुम् रुद्रा पवितो यक्षशिलाः सहस्रयो वैश्वगुम्हेन धीमहे असव्यो वसर्पतिनीलग्रीवो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे असोये अस्य दत्तारोहन्तेभ्यो करन्नमः प्रमुञ्च सन्मनस्त्वमुभयोराग्नियोर्जा राष्ट्रते हस्तैषवः पराता भगवोपा अवदत्य सनस्त्वम् सहस्राक्षजते शुते निशीर्यशल्यानाम् मुखा शिवो नः सुमना भव विद्यन्तनः कवर्दिनो विशल्यो बाणवागुम् मुदा अनेशम् अस्तेशवाहुरस्य निशङ्गसिः राधेः कर्मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते हस्तायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते सन्ननो हेतिरस्मान् ऋणक्तु विश्वतः अथो यविषुरिस्तवारे अस्मन्निषेहितम् नमो हिरण्यवाहवे सेतान्ये दिशान्धवदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् वदये नमो नमः सस्मिङ्गलाय त्रिषेमते पथीनाम् वदये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् वदये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् वदये नमो नमो भुवस्तिहेत्यै जगताम् वदये नमो नमो रुद्राय तथा विने क्षेत्राणाम् वदये नमो नमः सूताय हन्त्याय वनानाम् वदये नमो नमो रोहिताय स्थवदये वृक्षाणाम् वदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् वदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् वदये नमो नम उच्चैर्घोषाय गन्धयदेवत्तीनाम् वदये नमो नमः प्रसवीताय धावते सत्त्वनाम् वदये नमः नमः सहमानाय निव्याधिनाभ्याधिनीनाम् वदये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् वदये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् वदये नमो नमो मञ्जले परिमञ्जले सायूनाम् वदये नमो नमो नितेरवे परिजनायारण्यानाम् वदये नमो नमः श्रिकाविभ्यो जिगारुम् सद्भ्यो मुष्णदाम् वदये नमो नमो श्रीमद्भ्यो नक्तञ्जरभ्यः प्रगन्तानाम् वदये नमो नम उष्णेशिने गिरिचराय कुलञ्चानाम् वदये नमो नमः ईशमद्भ्यो धन्वाविभ्यश्च वो नमो नम आधन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो दानभ्यश्च वो नमो नमस्तिष्ठभ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभावलिभ्यश्च वो नमो नमो अश्वेभ्यो श्रवलिभ्यश्च वो नमः
रथकारेभ्यश्च वो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो ऋषिभ्यो रन्ध्रभ्यश्च वो नमो गृहयुभ्यश्वनिभ्यश्च वो नमस्वभ्यश्च मलिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिनिष्ठाय च नमो गीहृष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चातिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः स्तोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च तामसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वविन्धते च नमो कर्मिणे च वरोचिने च नमो बिल्मिने च कपतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुचिमते च नमः तीक्ष्णे शवेतायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्थ्याय च नमः काट्याय च नीत्याय च नमः स्तोत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च दप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च मूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च लाध्याय च नमः षष्ठाय च फेन्याय च नमः शिवत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः किगंशिलाय च क्षयणाय च नमः प्रबद्धिने च पुलस्थये च नमो गोष्ठ्याय च गृह्याय च नमः स्कल्प्याय च गेह्याय च नमः काट्याय च नक्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्ण्याय च सूर्ण्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पकुरमाणाय च विघ्नते च नमः खिलते च प्रखिलते च नमो वक्किरितेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निदहतेभ्यो नमः आमीवत्केभ्यः द्राभे अन्धरस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामत राधे रुद्रशिवा तनोः शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तवसे कपद्मिने क्षेत्रीराय प्रपरामहे मतिम् रसानश्चमसद्धिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् ऋणानो रुद्रोतनो वयस्कृति क्षेत्रीराय नमसा विधेमते यच्छन्तयोष्टमनुराय ते पिता तदश्यामतवरुद्रप्रणीतो मानो महान्तमुतमानो अर्धकं मानौक्षन्तमुतमानौक्षिरम् मानो वसेः पितरं मोदमातरं प्रियामानस्तनवो रुद्रवीर्षः
ददागहि विनीतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यभस्मन्यवन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखादृशे सहस्राणि सहस्रशो ये रुद्राभिः भूम्याः तेषागुं सहस्रयोजने वसन्तानि तन्वसे तस्मिन् महत्यर्णवेऽन्तरिक्षे भवाभिः नीलग्रीवाश्चितिकण्ठाः सर्वाः क्षमाकराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रापश्रिताः हे वृक्षेषु तस्मिन्दरा नीलग्रीवाविलोहिताः हे भूतानामधिपतयो विषणासक्तवर्धिनः हे अन्येषु विरुध्यन्ति मात्रेषु विमतो जनाः हे पचान्मधिरक्षयमेवृथायुग्युधः ये तीर्थानि प्रचरन्ति सुगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वसन्वानि तन्वसे नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दशप्राचीर्दश दक्षिणा दश प्रतीतीर्दशोदितीर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विश्वायश्चनोद्वेष्टिनं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् पर्वारुकमिवबन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमयुतं वाषा